అందరికీ నమస్కారం శ్రీ పైన ఛానల్ స్వాగతం సుస్వాగతం ఈరోజు శరన్నవరాత్రి పదవ రోజు మహర్నవం సందర్భంగా అందరికీ మీకు మీ కుటుంబ సభ్యులందరికీ శుభాకాంక్షలు ఈరోజు మహర్నవం సందర్భంగా మనం అమ్మవారిని కీర్తించుకుందాం ऐ गिरिनन्दिनि नन्दित मेदिनि विश्वविनोदिनि नन्दिनिते गिरिवरविन्द्यशिरोदिनिवासिनि विष्णुविलासिनि जिष्णुनिते भगवति हे सितकण्ठकुटुम्बिनि भूरिकुटुम्बिनि भूरिकृते जय जय हे महिषा सुरमद्दिनि रम्यकपद्दिनि शैलसुते सुरवरवर्षिणि दुर्दरदर्शिनि दुर्मुखमर्षिणि हर्षरते त्रिभुवनपोषिणि शङ्करतोषिणि कल्मषमोषिणि निघोरते धनुजनिरोषिनिरितिसुतरोषिनि दुर्मदशोषिणि सिन्धुसुते जय जय हे महिषासुरमद्दिनि रम्यकपद्दिनि शैलसुते ययि जगदम्ब वनप्रियवासिनि हासरते मधुरे मधु कैटव शृङ्गनिजालयमध्यगते मधुमधुरे मधुकैटवभञ्जिनि रासरते। जय जय हे महिषासुरमद्दिनि सम्यक् पद्दिनि शैलसुते

सम्यक् पद्दिनिशैलसुते ऐरणदुर्मदशत्रुवधोदितदुद्धरनिर्जरशक्तिभृते चतुरविचारणधुरीण महाशिवदूतकृतप्रभादि प्रमादाधिपते दुरितदुरीह दुराशय दुर्मतिदानवदूतकृतान्तमा जय जय हे महिषासुरमद्दिनि रम्यकपद्दिनि शैलसुते ऐ शरणागतवैरिवधूवरवीरवराभयं तायकरे त्रिभुवनमस्तकशूलविरोधि शिरोदिकृतामलसूलकरे धुमि धुमि तामरदुन्दुबिनादमहोमुखरीकृत तिग्मकरे जय, जय जय हे महिषासुरमद्दिनि रम्यकपद्दिनि शैलसुते ऐ निजहुंकृति मात्रनिताकृतिधूम्रविलोचनदूम्रस्यते समरविशोषितशोषितबीजसमुद्भवशोणितबीजलते शिव शिवसुम्ब निशुम्बमहाहवतत्पितभूतपि साचरते जय जय हे महिषासुरमद्दिनि शैलसुते धनुरनुसङ्गररणक्षणसङ्गपरिस्फुरदङ्गनटत्कटते कनकपि सङ्गपुषस्कनिशङ्गरसद्भुटशृङ्गहतावटके कृतचतुरङ्गबलक्षितिरङ्गघटद्बहुरङ्ग కే జయ జయ హే మహిషాసురమద్దిని రమ్యక పద్దిని శైలసుతే రెండో భాగం ఇంకొకసారి చదువుకుందాం ధన్యవాదాలు